यस्ते मन्यो विधत्वद्रसाय कसः ओजः पुष्यति विश्वामनुषके साक्यामदा समार्यन्त्वया युजा सहस्कृतेन सहसा सहस्वता मन्युरिन्द्रो मन्युरेवास देवो मन्युर्होता वरुणो जातवेदाः मन्युं विषायीळते मानुषीर्याः पाहिनो मन्यो तपसा सजोषाः अभीः मन्यो तपसस्तवीयान् तपसा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसोऽन्याभारात्पन्नाः त्वं हि मन्यो अभिभूत्योजा स्वयंभूर्भामो अभिमातिशाः विश्वदर्शनिः सहुरिः सहावानस्मास्वजः पृतानासुधेहि अभागः सन्नपपरेतो अस्मित वक्रत्वा तविषस्य प्रचेतः तन्त्वा मन्यो अक्रतुर्जिहीणाहं स्वतनोर्बलदेया यमेहि अयन्ते अस्म्युपमे यर्वाङ् प्रातिथेनः सहुरे विश्वधायः मन्यो वज्रन्नभिमामाववृत्सहना वदस्यो घृतबोध्यापेः अभिप्रेहि दक्षिणतो भवमेधा वृत्राणि जङ्घना बभूरि जुहोमीते धरुणं मध्वो अग्रमुभ उपां सुप्रथमा पीबवा त्वया मन्यो सरथमारुजन्तो हर्षमाणासो धृषिता मारुत्वः दिग्मेषव आयुधा संशिशाना अभिप्रयन्तु नरो अग्निरूपाः अग्निरेव मन्यो त्विजितः सहस्रेण नीर्णः सहुरे भूतयेधि हत्वा शत्रून् विभाजस्व वेद ओजो मिमानो विमृधो नुदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् वृणन् प्रवृणन् प्रेहि शत्रून् उग्रन्ते पाजो नन्वारुरुद्धे वशीवशं नयस एकजत्वम् एको बहो नामासि मन्यवीळितो विषम् विजयुधये संशीषाधि अकृत्तरुक्तया युजावयन्त्यमन्थं घोषम् विजयाय कृण्महे विजेशकृदिन्द्रजिवानवप्रभो ओस्माकं मन्यो अधिपा भवेह प्रियन्ते नाम सहुरे गृणीमसि विद्मातमुत्सै यथा बभूथा आभूत्या सहजा वज्रसायकसः बिभर्ष्य विभूत उत्तरम् कृत्वा न मन्यो सहमेत्येधि महाधनस्य पुरुहूत संसृजे संदृष्टं धनमुभयं
समाकृतमस्मभ्यं दत्तां वरुणश्च मन्युः भियं दधाना हृदयेषु शत्रवः पराजितासो अपनिलायन्तां धन्वनागधन्वनाजिञ्जाय मधन्वना तीव्राः समदो जयेम धनुःशत्रोरपकामं कृणोति धन्वना सर्वा प्रदिशो जयेम देवसुवामेतानि हविगुंषि भवन्ति एतावन्तो वै देवानागो सवाः त एवास्मै सवां प्रयच्छन्ति त एनगो सुवन्ते अग्निरेवैनं गृहपतीनागो सुवते सोमो वनस्पतीनां रुद्रः पशूनां बृहस्पतिर्वाचाम् इन्द्रो ज्येष्ठानां मित्रः सत्यानां वरुणो धर्मपतीनाम् एतदेव सर्वं भवति सविता त्वा प्रसवानागो सुवतामिति हस्तं गृह्णाति प्रसूत्यै ये देवा देवसुवस्थेत्याह यथा यजुरेवैतत् महते क्षत्राय महत आधिपत्याय महते जानराज्यायेत्याह आशिषमेवैतामाशास्ते येष वो भरता राजा सोमोऽस्माकं ब्राह्मणानागो राजेत्याह तस्मात् सोमराजानो ब्राह्मणाः प्रथित्यन्नाम राज्यमधायीत्याह राज्यमेवास्मिन् प्रतिदधाति यो वैता ब्रह्मणो वेद अमृतेनावृता पुरीं तस्मै ब्रह्म च ब्रह्मा च आयुः कीर्तिं प्रजां ददुः श्रियः कान्ताय कल्याणनिधये निधयेऽर्थिनाम् श्रीवेङ्कटनिवासाय श्रीनिवासाय मङ्गलम् సతులాలా ఓ సతులాలా చూడరే శ్రావణ బహుళాష్టమి కతలాయ నడురేయి కలిగి శ్రీకృష్ణుడు సతులాలా ఓ
ಎಂದೆಂದಿಗೂ ನಿನ್ನ ಪಾದವೇ ಗತಿಯೋ ಗೋವಿಂದ ಬಾರೈ ಎನ್ನ ಹೃದಯ ಮಂದಿರಕ್ಕೆ ಎಂದೆಂದಿಗೂ ನಿನ್ನ ಪಾದವೇ ಗತಿಯೋ ಮೊದಲಿಲ್ಲಿ ಬರ
ఓ